प्रियमित्राणि नमस्कारः। दशमकक्ष्यायाः शेमुषी इति पाठ्यपुस्तकस्य संस्कृतसंवर्धनप्रतिष्ठानद्वारा प्रस्तुते अस्मिन् अनुशिक्षणे भवतां हार्दं स्वागतम्। अद्य वयम् एतस्य पाठ्यपुस्तकस्य 11 पाठं पठामः। पाठस्य नाम अस्ति प्राणेभ्योऽपि प्रियः सुहृद् इति। अस्मिन् पाठे भागत्रयम् अस्ति। आदौ वयं प्रथमं भागं पठामः। पाठशीर्षकस्य विवरणं पश्यामः। पाठस्य शीर्षकम् अस्ति प्राणेभ्योऽपि प्रियः सुहृद् इति। प्राणेभ्यः अपि प्रियः सुहृद्। अधुना एतस्य पदपरिचयं भावार्थं च पश्यामः। प्राणेभ्योऽपि। अत्र प्राणेभ्यः अपि इति विच्छेदः अस्ति। अत्र विसर्गसन्धिः पूर्वरूपसन्धिः च अस्ति। प्राणेभ्यः इत्यत्र प्राण इति अकारान्तपुल्लिङ्गशब्दः पञ्चमी विभक्तिः बहुवचनम् अस्ति। जीवनात् इति अर्थः। अपि इति अव्ययम् अस्ति। प्रियः इत्यत्र प्रिय इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। स्नेही इति अर्थः। सुहृद् इत्यत्र सुहृद् इति दकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। मित्रम् इति अर्थः। अधुना एतस्य भावावबोधनं पश्यामः। सुहृद् अर्थात् मित्रम्। मित्रं कीदृशं भवति? मित्रं प्रियं भवति। किं मित्रं प्राणेभ्यः अपि अधिकं प्रियं भवति? आम्, मित्रं प्राणेभ्यः अपि अधिकं प्रियं भवति। कस्य जीवनात् अपि मित्रं प्रियम् अभवत्? चन्दनदासस्य जीवनात् अपि मित्रं प्रियम् अभवत्। एषः चन्दनदासः कः आसीत्? एषः चन्दनदासः मुद्राराक्षसस्य मित्रम् आसीत्। अस्मिन् पाठे वयं चन्दनदासस्य मित्रधर्मस्य विषये पठामः। अधुना भूमिकां पश्यामः। अयं नाट्यांशः महाकविविशाखदत्तस्य मुद्राराक्षसम् इत्यस्य नाटकस्य प्रथमात् अङ्कात् उद्धृतः अस्ति। नाटकस्य अस्मिन् भागे चन्दनदासः स्वमित्रस्य कृते प्राणत्यागं कर्तुम् अपि तत्परः अस्ति। अस्मिन् कथानके नन्दनवंशस्य विनाशानन्तरं ये जनाः तस्य हितम् इच्छन्ति स्म तेषां बन्धनक्रमे चाणक्यः चन्दनदासं गृह्णाति। यद्यपि चन्दनदासः बद्धः आसीत् तथापि सः अमात्यादीनां गुप्तस्थानविषये किमपि रहस्यं न उक्तवान्। राजदण्डस्य भये समुपस्थिते अपि सः रहस्यं न प्रकटयति, अपि तु राजदण्डं स्वीकृत्य निजमित्रे स्वकीयां निष्ठां ज्ञापयति। अधुना एतं नाट्यांशं पश्यामः। वत्स, मणिकारश्रेष्ठिनं चन्दनदासमिदानीं द्रष्टुमिच्छामि। तथेति। निष्क्रम्य चन्दनदासेन सह प्रविश्य इतः इतः श्रेष्ठिन् उभौ परिक्रामतः उपसृत्य उपाध्याय अयं श्रेष्ठी चन्दनदासः जयत्वार्यः श्रेष्ठिन्
स्वागतं ते अपि प्रचीयन्ते संव्यवहाराणां वृद्धिलाभाः आत्मगतम् अत्यादरः शङ्कनीयः। प्रकाशम् अथ किम् आर्यस्य प्रसादेन अखण्डिता मे वणिज्या। भोः श्रेष्ठिन् प्रीताभ्यः प्रकृतिभ्यः प्रतिप्रियमिच्छन्ति राजानः। आज्ञापयतु आर्यः किं कियच्च अस्मज्जना दृश्यते इति। भोः श्रेष्ठिन् चन्द्रगुप्तराज्यमिदं न नन्दराज्यं। नन्दस्यैव अर्थसम्बन्धः प्रीतिमुत्पादयति। चन्द्रगुप्तस्य तु भवतामपरिक्लेश एव। सहर्षम् आर्य अनुगृहीतोऽस्मि। भोः श्रेष्ठिन् स चापरिक्लेशः कथमाविर्भवति इति ननु भवता प्रष्टव्याः स्मः। आज्ञापयतु आर्यः। राजनि अविरुद्धवृत्तिर्भव। आर्य कः पुनर्धन्यो राज्ञो विरुद्ध इति आर्येणावगम्यते। भवानेव तावत् प्रथमं कर्णौ पिधाय शान्तं पापं शान्तं पापं कीदृशस्त्रीणामग्निना सह विरोधः। अयमीदृशो विरोधः यत् त्वमद्यापि राजापथ्यकारिणोमात्यराक्षसस्य गृहजनं स्वगृहे रक्षसि। आर्य अलीकमेतत् केनाप्यनार्येण आर्याय निवेदितम्। भोः श्रेष्ठिन् अलमाशङ्कया भीताः पूर्वराजपुरुषाः पौराणामिच्छतामपि गृहेषु गृहजनं निक्षिप्य देशान्तरं व्रजन्ति। ततस्तत्प्रच्छादनं दोषमुत्पादयति। एवं नु इदं तस्मिन् समये आसीदस्मद्गृहे अमात्यराक्षसस्य गृहजन इति। पूर्वम् अनृतम् इदानीम् आसीत् इति परस्परविरुद्धे वचने। आर्य तस्मिन् समये आसीदस्मद्गृहे अमात्यराक्षसस्य गृहजन इति। अथेदानीं क्व गतः न जानामि। कथं न ज्ञायते नाम। भोः श्रेष्ठिन् शिरसि भयम् अतिदूरं तत्प्रतिकारः। आर्य किं मे भयं दर्शयसि। सन्तमपि गेहे अमात्यराक्षसस्य गृहजनं न समर्पयामि किं पुनरसन्तम्। चन्दनदास एष एव ते निश्चयः। बाढम् एष एव मे निश्चयः। स्वगतम् साधु चन्दनदास साधु। सुलभेष्वर्थलाभेषु परसंवेदने जने क इदं दुष्करं कुर्यादिदानीं शिविना विना। अधुना नाटकस्य विवरणं पश्यामः। चाणक्यः वत्स मणिकारश्रेष्ठिनं चन्दनदासमिदानीं द्रष्टुमिच्छामि। अधुना पदपरिचयं भावार्थं च पश्यामः। चाणक्यः इत्यत्र चाणक्य इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। चन्द्रगुप्तस्य गुरुः इति अर्थः। वत्स इत्यत्र वत्स इति अकारान्तपुल्लिङ्गशब्दः सम्बोधने एकवचनम् अस्ति। अर्थात् चाणक्यशिष्यः। मणिकारश्रेष्ठिनम् इत्यत्र मणिकारश्रेष्ठिन् इति नकारान्तपुल्लिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति। रत्नादीनां व्यापारिणम् इति अर्थः।
अत्र समासं पश्यामः। मणिं करोति इति मणिकारः उपपदतत्पुरुषसमासः। मणिकारः च असौ श्रेष्ठी च मणिकारश्रेष्ठी तं मणिकारश्रेष्ठिनं कर्मधारयः समासः। चन्दनदासम् इत्यत्र चन्दनदास इति अकारान्तपुल्लिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति। चन्दनदासः इति नामकम् इदानीम् इति कालबोधार्थकम् अव्ययम् अस्ति। अधुना इति अर्थः। द्रष्टुम् इति तुमुन्नन्तम् अव्ययम् अस्ति। दर्शनं कर्तुम् इति अर्थः। अत्र दृश् इति धातुः तुमुन् इति प्रत्ययः अस्ति। इच्छामि इत्यत्र इष् इति परस्मैपदी धातुः कर्तरि लट्लकारः उत्तमपुरुषः एकवचनम् अस्ति। अर्थात् इच्छां करोमि। अधुना भावावबोधनं पश्यामः। इच्छामि अर्थात् इच्छां करोमि। वत्स, मणिकारश्रेष्ठिनं चन्दनदासमिदानीं द्रष्टुमिच्छामि इत्यस्मिन् वाक्ये कः द्रष्टुम् इच्छति? वत्स, मणिकारश्रेष्ठिनं चन्दनदासमिदानीं द्रष्टुमिच्छामि इत्यस्मिन् वाक्ये चाणक्यः द्रष्टुम् इच्छति। चाणक्यः कं द्रष्टुम् इच्छति? चाणक्यः चन्दनदासं द्रष्टुम् इच्छति। चाणक्यः कीदृशं चन्दनदासं द्रष्टुम् इच्छति? चाणक्यः रत्नवणिजं चन्दनदासं द्रष्टुम् इच्छति। चाणक्यः रत्नवणिजं चन्दनदासं कदा द्रष्टुम् इच्छति? चाणक्यः रत्नवणिजं चन्दनदासम् इदानीं द्रष्टुम् इच्छति। वत्स इति पदस्य प्रयोगं कः करोति? वत्स इति पदस्य प्रयोगं चाणक्यः करोति। चाणक्यः वत्स इति पदस्य प्रयोगं कस्य कृते करोति? चाणक्यः वत्स इति पदस्य प्रयोगं स्वशिष्यस्य अर्थात् शार्ङ्गरवस्य कृते करोति। शिष्यः वदति, तथेति। निष्क्रम्य चन्दनदासेन सह प्रविश्य इतः इतः श्रेष्ठिन्। अधुना पदपरिचयं पश्यामः। शिष्यः इत्यत्र शिष्य इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। शार्ङ्गरवः इति अर्थः। तथेति अत्र तथा इति विच्छेदः। अत्र गुणसन्धिः अस्ति। तथा इति अव्ययम् अस्ति। इति अव्ययम् अस्ति। निष्क्रम्य इति ल्यबन्तम् अव्ययम् अस्ति। निर्गमनं कृत्वा इति अर्थः। अत्र निस् इति उपसर्गः, क्रम इति धातुः, ल्यप् प्रत्ययः च अस्ति। चन्दनदासेन इत्यत्र चन्दनदास इति अकारान्तपुल्लिङ्गशब्दः तृतीया विभक्तिः एकवचनम् अस्ति। चन्दनदासव्यापारिणा इति अर्थः। सः इति अव्ययम् अस्ति। सार्धम् इति अर्थः। प्रविश्य इति ल्यबन्तम् अव्ययम् अस्ति। प्रवेशं कृत्वा इति अर्थः। अत्र प्र इति उपसर्गः, विश् इति धातुः, ल्यप् इति प्रत्ययः अस्ति। इतः इति अव्ययम् अस्ति। अर्थात् अस्मात् स्थानात्। श्रेष्ठिन् इत्यत्र श्रेष्ठिन् इति नकारान्तपुल्लिङ्गशब्दः सम्बोधने एकवचनम् अस्ति। व्यापारिन् इति अर्थः। अधुना अस्य भावावबोधनं पश्यामः। शिष्यः किं वदति? शिष्यः तथा अस्तु इति वदति। शिष्यः कदा तथा अस्तु इति वदति? शिष्यः
यदा चाणक्यः चन्दनदासेन सह मेलितुं शिष्यं वदति तदा तथा अस्तु इति वदति। प्रविश्य अर्थात् प्रवेशं कृत्वा। कः प्रवेशं करोति? शिष्यः प्रवेशं करोति। शिष्यः केन सह प्रवेशं करोति? शिष्यः चन्दनदासेन सह प्रवेशं करोति। शिष्यः श्रेष्ठिनं कथं मार्गं दर्शयति? शिष्यः इतः इतः श्रेष्ठिन् इति कृत्वा श्रेष्ठिनं मार्गं दर्शयति। उभौ परिक्रामतः। अत्र पदपरिचयं भावार्थं च पश्यामः। उभौ इत्यत्र उभ इति अकारान्तसर्वनामपुल्लिङ्गशब्दः प्रथमा विभक्तिः द्विवचनम् अस्ति। चन्दनदासः शिष्यः च इति अर्थः। परिक्रामतः इत्यत्र परि इति उपसर्गः परस्मैपदी क्रम इति धातुः कर्तरि लट् लकारः प्रथमपुरुषः द्विवचनम् अस्ति। परिक्रमणं कुरुतः इति अर्थः। अधुना भावावबोधनं पश्यामः। परिक्रामतः अर्थात् परितः भ्रमणं कुरुतः। उभौ परिक्रामतः अस्मिन् वाक्ये उभौ इति पदं कयोः कृते प्रयुक्तम्? उभौ परिक्रामतः अस्मिन् वाक्ये उभौ इति पदं शिष्यस्य चन्दनदासस्य च कृते प्रयुक्तम्। कौ परिक्रमणं कुरुतः? उभौ अर्थात् शिष्यः चन्दनदासः च परिक्रमणं कुरुतः। शिष्यः चन्दनदासः च किं कुरुतः? शिष्यः चन्दनदासः च परिक्रमणं कुरुतः। शिष्यः उपसृत्य उपाध्याय अयं श्रेष्ठी चन्दनदासः। अधुना पदपरिचयं भावार्थं च पश्यामः। उपसृत्य इति ल्यबन्तम् अव्ययम् अस्ति। समीपं गत्वा इति अर्थः। उप इति उपसर्गः श्री इति धातुः ल्यप् इति प्रत्ययः। उपाध्याय इत्यत्र उपाध्याय इति अकारान्तपुल्लिङ्गशब्दः सम्बोधने एकवचनम् अस्ति। आचार्य इति अर्थः। अयम् इत्यत्र इदम् इति मकारान्तसर्वनामपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। एतत् पदं विशेषणम् अस्ति, अर्थात् एषः चन्दनदासः इति अर्थः। श्रेष्ठी इत्यत्र श्रेष्ठिन् इति नकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। एतत् पदं विशेषणम् अस्ति। व्यापारी इति अर्थः। चन्दनदासः इत्यत्र चन्दनदास इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। एतत् पदं विशेष्यम् अस्ति। अधुना भावावबोधनं पश्यामः। कः समीपं गत्वा वदति? शिष्यः समीपं गत्वा वदति। शिष्यः कस्य समीपं गत्वा वदति? शिष्यः आचार्यस्य समीपं गत्वा वदति। शिष्यः आचार्यस्य समीपं गत्वा किं वदति? शिष्यः आचार्यस्य समीपं गत्वा अयं श्रेष्ठी चन्दनदासः इति वदति। अत्र उपाध्याय इति सम्बोधनपदं कस्य कृते प्रयुक्तम्? अत्र उपाध्याय इति सम्बोधनपदं चाणक्यस्य कृते प्रयुक्तम्। चन्दनदासः जयत्वार्यः। अधुना पदपरिचयं भावार्थं च पश्यामः। जयत्वार्यः अत्र जयतु आर्यः इति विच्छेदः अस्ति,
अत्र यण्सन्धिः अस्ति। जयतु इत्यत्र परस्मैपदी जि इति धातुः कर्तरि लोट् लकारः प्रथमपुरुषः एकवचनम् अस्ति। विजयताम् इति अर्थः। आर्यः इत्यत्र आर्य इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। श्रेष्ठः इति अर्थः। अधुना भावावबोधनं पश्यामः। जयतु अर्थात् जयः भवतु। कस्य जयः भवतु? चाणक्यस्य जयः भवतु। चाणक्यस्य जयः भवतु इति कः वदति? चाणक्यस्य जयः भवतु इति चन्दनदासः वदति। चन्दनदासः कस्य कृते आर्यः इति पदस्य प्रयोगं करोति? चन्दनदासः चाणक्यस्य कृते आर्यः इति पदस्य प्रयोगं करोति। चाणक्यः श्रेष्ठिन् स्वागतं ते। अपि प्रचीयन्ते संव्यवहाराणां वृद्धिलाभाः। अधुना अस्य पदपरिचयं भावार्थं च पश्यामः। स्वागतम् इत्यत्र स्वागत इति अकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। अभिनन्दनम् इति अर्थः। ते इत्यत्र युष्मद् इति दकारान्तसर्वनामपुल्लिङ्गशब्दः षष्ठी विभक्तिः एकवचनम् अस्ति। चन्दनदासस्य इति अर्थः। अपि इति अव्ययम् अस्ति। अर्थात् किं? प्रचीयन्ते इत्यत्र प्र इति उपसर्गः उभयपदी चि इति धातुः कर्मणि लट्लकारः प्रथमपुरुषः बहुवचनम् अस्ति। वृद्धिं प्राप्नुवन्ति इति अर्थः। संव्यवहाराणाम् इत्यत्र संव्यवहार इति अकारान्तपुल्लिङ्गशब्दः षष्ठी विभक्तिः बहुवचनम् अस्ति। व्यापाराणाम् इति अर्थः। वृद्धिलाभाः इत्यत्र वृद्धिलाभ इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः बहुवचनम् अस्ति। वृद्धिः लाभाः च इति अर्थः। वृद्धिः च लाभाः च इति वृद्धिलाभाः द्वन्द्वसमासः अस्ति। अधुना भावावबोधनं पश्यामः। स्वागतम् अर्थात् अभिनन्दनम्। कः चन्दनदासस्य अभिनन्दनं करोति? चाणक्यः चन्दनदासस्य अभिनन्दनं करोति। चाणक्यः कस्य अभिनन्दनं करोति? चाणक्यः श्रेष्ठिनः चन्दनदासस्य अभिनन्दनं करोति। प्रचीयन्ते अर्थात् वृद्धिः जायते। अत्र अपि इति पदं प्रश्नार्थे प्रयुक्तम्। वृद्धिः केषु जायते? वृद्धिः व्यापारेषु जायते। कस्य व्यापारेषु वृद्धिः जायते? चन्दनदासस्य व्यापारेषु वृद्धिः जायते। अपि प्रचीयन्ते संव्यवहाराणां वृद्धिलाभाः इत्येतस्य वाक्यस्य कः अर्थः अस्ति? किं चन्दनदासः व्यापारेषु वृद्धिः लाभाञ्च प्राप्नोति इति एतस्य वाक्यस्य अर्थः अस्ति। चन्दनदासः आत्मगतम् अत्यादरः शङ्कनीयः। अधुना एतस्य पदपरिचयं भावार्थं च पश्यामः। आत्मगतम् इत्यत्र आत्मगत इति अकारान्तनपुंसकलिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति। स्वमनसि चिन्तयति इति अर्थः। अत्यादरः इत्यत्र अत्यादर इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। अत्यधिकः सम्मानः इति अर्थः। शङ्कनीयः इत्यत्र शङ्कनीय इति अकारान्तपुल्लिङ्गशब्दः
प्रथमा विभक्तिः एकवचनम् अस्ति। शङ्कां कर्तुं योग्यः इति अर्थः। अधुना भावावबोधनं पश्यामः। शङ्कनीयः अर्थात् शङ्कां कर्तुं योग्यः। कः शङ्कां कर्तुं योग्यः? अत्यादरः शङ्कां कर्तुं योग्यः। अत्यादरः शङ्कां कर्तुं योग्यः भवति इति स्वमनसि कः चिन्तयति? अत्यादरः शङ्कां कर्तुं योग्यः भवति इति स्वमनसि चन्दनदासः चिन्तयति। प्रकाशम्। अथ किम् आर्यस्य प्रसादेन अखण्डिता मे वणिज्या? अधुना पदपरिचयं भावार्थं च पश्यामः। प्रकाशम् इत्यत्र प्रकाश इति अकारान्तपुल्लिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति। स्पष्टं वदति इति अर्थः। अथ इति अव्ययम् अस्ति। किम् इति प्रश्नार्थकम् अव्ययम् अस्ति। आर्यस्य इत्यत्र आर्य इति अकारान्तपुल्लिङ्गशब्दः षष्ठीविभक्तिः एकवचनम् अस्ति। अर्थात् चाणक्यस्य इति अर्थः। प्रसादेन इत्यत्र प्रसाद इति अकारान्तपुल्लिङ्गशब्दः तृतीया विभक्तिः एकवचनम् अस्ति। अनुग्रहेण इति अर्थः। अखण्डिता इत्यत्र अखण्डिता इति आकारान्तस्त्रीलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। बाधारहिता इति अर्थः। अत्र समासं पश्यामः। न खण्डिता अखण्डिता नयतत्पुरुषः समासः अस्ति। मे इत्यत्र अस्मद् इति दकारान्तसर्वनामपुल्लिङ्गशब्दः षष्ठीविभक्तिः एकवचनम् अस्ति। अर्थात् चन्दनदासस्य। वणिज्या इत्यत्र वणिज्या इति आकारान्तस्त्रीलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। वाणिज्यम् इति अर्थः। अधुना भावावबोधनं पश्यामः। प्रकाशम् अर्थात् अन्येषां श्रवणयोग्यं। चन्दनदासः किं प्रकाशं वदति? चन्दनदासः अथ किम् इति प्रकाशं वदति। अखण्डिता अर्थात् बाधारहिता। बाधारहितं किम् अस्ति? बाधारहितं वाणिज्यम् अस्ति। कस्य वाणिज्यं बाधारहितम् अस्ति? मे अर्थात् चन्दनदासस्य वाणिज्यं बाधारहितम् अस्ति। चन्दनदासस्य वाणिज्यं कस्य अनुग्रहेण बाधारहितम् अस्ति? चन्दनदासस्य वाणिज्यं चाणक्यस्य अनुग्रहेण बाधारहितम् अस्ति। चन्दनदासः आर्यस्य प्रसादेन अखण्डिता मे वणिज्या इति कं वदति? चन्दनदासः आर्यस्य प्रसादेन अखण्डिता मे वणिज्या इति चाणक्यं वदति। चाणक्यः भोः श्रेष्ठिन्, प्रीताभ्यः प्रकृतिभ्यः प्रतिप्रियमिच्छन्ति राजानः। अधुना पदपरिचयं भावार्थं च पश्यामः। भोः इति सम्बोधनार्थकम् अव्ययम् अस्ति। प्रीताभ्यः इत्यत्र प्रीता इति आकारान्तस्त्रीलिङ्गशब्दः पञ्चमी विभक्तिः बहुवचनम् अस्ति। एतत् पदं विशेषणम् अस्ति। प्रसन्नेभ्यः इति अर्थः। प्रकृतिभ्यः इत्यत्र प्रकृति इति इकारान्तस्त्रीलिङ्गशब्दः पञ्चमी विभक्तिः बहुवचनम् अस्ति। एतत् पदं विशेष्यम् अस्ति। प्रजाजनेभ्यः इति अर्थः। प्रतिप्रियम् इत्यत्र प्रतिप्रिय इति अकारान्तनपुंसकलिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति। प्रत्युपकारम् इति अर्थः। इच्छन्ति इत्यत्र परस्मैपदी इष् धातुः कर्तरि लट्लकारः प्रथमपुरुषः बहुवचनम् अस्ति। इच्छां कुर्वन्ति इति अर्थः। राजानः इत्यत्र राजन् इति नकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः
बहुवचनम् अस्ति। नृपाः इति अर्थः। अधुना भावावबोधनं पश्यामः। अत्र इच्छन्ति इति क्रियापदस्य कर्तृपदं किम् अस्ति? अत्र इच्छन्ति इति क्रियापदस्य कर्तृपदं राजानः इति अस्ति। प्रीताभ्यः प्रकृतिभ्यः अर्थात् प्रसन्नाभ्यः प्रजाभ्यः प्रतिप्रियम् अर्थात् प्रत्युपकारम्। राजानः किम् इच्छन्ति? राजानः प्रत्युपकारम् इच्छन्ति। के प्रत्युपकारम् इच्छन्ति? राजानः प्रत्युपकारम् इच्छन्ति। राजानः केभ्यः प्रत्युपकारम् इच्छन्ति? राजानः प्रजाजनेभ्यः प्रत्युपकारम् इच्छन्ति। कीदृशेभ्यः प्रजाजनेभ्यः राजानः प्रत्युपकारम् इच्छन्ति? प्रसन्नेभ्यः प्रजाजनेभ्यः राजानः प्रत्युपकारम् इच्छन्ति। अत्र श्रेष्ठिन् इति पदं कस्य कृते प्रयुक्तम्? अत्र श्रेष्ठिन् इति पदं चन्दनदासस्य कृते प्रयुक्तम्। चन्दनदासः आज्ञापयतु आर्यः किं कियच्च अस्मज्जनादृश्यते इति। अधुना पदपरिचयं भावार्थं च पश्यामः। आज्ञापयतु इत्यत्र आङ् इति उपसर्गः परस्मैपदिनः ज्ञा धातोः णिच् प्रत्ययः कर्तरि लोट् लकारः प्रथमपुरुषः एकवचनम् अस्ति। आदेशं ददातु इति अर्थः। किम् इति प्रश्नवाचकम् अव्ययम् अस्ति। कियत् इत्यत्र कियत् इति तकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। कियत् परिमाणम् इति अर्थः। च इति समुच्चयार्थकम् अव्ययम् अस्ति। अस्मज्जनादिष्यते अत्र अस्मज्जनात् इष्यते इति विच्छेदः। अत्र जष्ट्वसन्धिः अस्ति। अस्मज्जनात् इत्यत्र अस्मज्जन इति अकारान्तपुल्लिङ्गशब्दः पञ्चमी विभक्तिः एकवचनम् अस्ति। अर्थात् मत्तः चन्दनदासात् इति अर्थः। अत्र समासं पश्यामः। अस्माकं जनः अस्मज्जनः षष्ठीतत्पुरुषः समासः। तस्मात् अस्मज्जनात्। समासान्तर्गतं सन्धिं पश्यामः। अस्मत् जनः अस्मज्जनः अत्र जष्ट्वसन्धिः श्चुत्वसन्धिः च अस्ति। इष्यते इत्यत्र परस्मैपदी इष् इति धातुः कर्मणि लट् लकारः प्रथमपुरुषः एकवचनम् अस्ति। इच्छा क्रियते इति अर्थः। अधुना भावावबोधनं पश्यामः। आज्ञापयतु अर्थात् आज्ञां ददातु। आज्ञापयतु इति पदस्य कः अर्थः अस्ति? आज्ञापयतु इति पदस्य आज्ञां ददातु इति अर्थः अस्ति। इष्यते अर्थात् इच्छा क्रियते। चाणक्यः किमपि इच्छति इति कः चिन्तयति? चाणक्यः किमपि इच्छति इति चन्दनदासः चिन्तयति। किं कियच्च अस्मज्जनात् इष्यते इति कः पृच्छति? किं कियच्च अस्मज्जनात् इष्यते इति चन्दनदासः पृच्छति। चन्दनदासः किं कियच्च अस्मज्जनात् इष्यते इति कं पृच्छति? चन्दनदासः किं कियच्च अस्मज्जनात् इष्यते इति चाणक्यं पृच्छति। किं कियच्च अस्मज्जनात् इष्यते इत्यस्य वाक्यस्य अर्थः कः? चाणक्यः अस्मात् चन्दनदासात् किं कियताप्रमाणेन च इच्छति इति अस्य वाक्यस्य अर्थः अस्ति। मित्राणि, एषः प्रथमः भागः अत्रैव सम्पन्नः। अग्रिमे भागे पुनः मेलिष्यामः। धन्यवादः।